व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिकरुचिरे पुण्डरीके निषण्णः अम्लानशीरमृतवृषदैरंसभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। मान्याः एतस्य पटलस्य द्रष्टारः श्रोतारः विद्वांसः समेऽपि जिज्ञासवः विद्यार्थिनः विद्यार्थिन्यश्च सर्वेपि अन्ये जिज्ञासवः सहृदयाः एतस्य पटलस्य सञ्चालकः व्यवस्थापकश्च राजकुमारः सर्वेषाम् एतस्मिन् व्याख्यानविषये स्वागतं वर्तते। अद्य पुनः अग्रे सरामः। विषयः भवति तत्र शब्दस्य स्वरूपं कीदृशं भवेदिति। तत्र तावत् वैयाकरणाः स्फोटात्मकं शब्दं स्वीकुर्वन्ति, अन्ये च नैयायिकप्रभृतयः ध्वनिरूपं शब्दं स्वीकुर्वन्ति। मीमांसकाश्च केवलं वर्णरूपम् अर्थात् अक्षररूपं शब्दं स्वीकुर्वन्ति। इति तेषां सर्वेषां मतवैभिन्यं वर्तते एतादृशम्। तत्र तावत् वर्णविषये पक्षद्वयं तावत् पूर्वं स्वीक्रियते। प्रथमः पक्षः भवति नैयायिकानां, ते वर्णानाम् उत्पत्तिं मन्यन्ते। उत्पत्तिपक्षे कीदृशी व्यवस्था भवति, यतोहि यथा ह्यः उक्तम् आसीत् यत् इच्छा प्रयत्नः अर्थात् क्रिया ज्ञानम् इति क्षणद्वयावस्था भवति। उत्पद्यते तिष्ठति नश्यति। प्रथम अर्थात् उत्पत्ति क्षणे तस्य स्थितिः मन्यते, द्वितीय क्षणे च स्थितिः मन्यते, तृतीय क्षणे नश्यति। तो प्रथम क्षणे यथा घट इत्युच्चारणे तत्र घकारः उपस्थितः भवति उत्पत्ति क्षणे, द्वितीय क्षणे यदा घ घटकस्य अकारस्य उच्चारणं भवति तदा घ इति अ इति ज्ञायते, किन्तु यदा टकारस्य उच्चारणं भवति तदा घ इति नश्यति। फलतः घट इति आन् पूर्वी कदाचिदपि न सम्भवः इति कृत्वा तादृश अर्थबोधः न स्यात्। अत एव उत्पत्तिपक्षः शोभना नास्ति इति ते कथयन्ति। एवम् अभिव्यक्तिपक्षेऽपि अभिव्यक्तीनां प्रकाशनं, तादृशप्रकाशनं केवलं तत्र तत्तत् उच्चरितानां शब्दानां तादृशरूपेण वर्णानां तादृशरूपेण उपस्थितिः। उत्पत्तिपक्षेऽपि इत्थं कथयति यत् तत्र अभिव्यक्तिपक्षे यद्यपि तत्र वर्णस्य ज्ञानं भवति, किन्तु तत्र समुदायत्वं नागन्तुमर्हति। एतस्मिन् विषये तत्र अनेके पक्षाः स्फोटस्य कथिताः सन्ति। तेषां विषये वदामि। तत्र एतस्मिन् विषये शब्दसाक्षात्कारविषये तार्किकानां मतत्रयम्। प्रथमं वर्तते भवन्तूनां वर्णाः अनित्याः, तथापि उत्तरोत्तरवर्णे पूर्ववर्णवत्वम् अव्यहितोत्तर सम्बन्धेन संस्कारवशात् गृह्यते इति पदस्य प्रत्यक्षत्वात् शाब्दबोधः भवति इति एकः पक्षः। द्वितीयः पक्षः वर्तते पूर्ववर्णजाः शब्दाः शब्दज शब्दन्यायेन चरमवर्णप्रत्यक्षपर्यन्तं जायमानः एव भवन्ति इति
पदप्रत्यक्षं भवति। अर्थात तत्र यथा जलस्य तरंगः भवति, तो एकः तरंगः अन्य तरंगम् उत्पाद्य स्वतः स्वयं नश्यति। एवं तत्तरंगाः तत्र तटपर्यन्तं गच्छन्ति। तथैव शब्दाः अपि उत्पन्नाः शब्दाः स्वसदृशम् अन्यं शब्दम् उत्पाद्य यद्यपि द्वितीयक्षणानन्तरं तृतीयक्षणे ते नश्यन्ति, तथापि अन्यं शब्दम् उत्पाद्यन्ते इति कृत्वा शब्दानां स्थितिर्भवति शाब्दबोधपर्यन्तम् इति। तृतीयः पक्षः वर्तते पूर्ववर्णानुभवजन्यसंस्कार सदृचीन चरमवर्णानुभवतः शाब्दबोधः भवति इत्येवं रूपेण पक्षत्रयं दत्तं वर्तते। एतेषां क्रमशः निराकरणमपि आचार्यैः क्रियते। यतोहि यः प्रथमः पक्षः तत्र पूर्ववर्णवत्वम् उत्तरोत्तरवर्णे अभित्युत्तर संबंध संस्कर्षात् गृह्यते इति कथनं वर्तते। तो यथा अस्माभिः कथितं यत् यद् घकारः उच्चार्यते तर्हि द्वितीयक्षणे घकारः तिष्ठति, द्वितीयक्षणे तावत् तत्र अकारस्य उच्चारणं भवति, तृतीयक्षणे तत्र टकार उच्चारण समये घकारः नश्यति। फलतः अत्र विद्यमान अविद्यमानयोः परस्परम् अव्यहितोत्तर संबंधस्य स्थितिः न भवितुमर्हति। अतः पद प्रत्यक्षानुपत्तिः वर्तते। तो नष्ट विद्यमानयोः तत्र विहितोत्तर संबंधाभावात् पद प्रत्यक्षानुपत्तिर्भवते। द्वितीय क्षणे यः तत्र बीचितरंग न्यायेन शब्द न्यायेन तत्र पद प्रत्यक्ष उत्पादनं यत् कृतं वर्तते तत् भवतु नाम तत् पद प्रत्यक्षं भविष्यति। किन्तु पदं यथा तत्र तरंगे गत्वा तरंगः तटं गत्वा नश्यति, तथैव पद प्रत्यक्ष समये एव पदस्य अभावात् शाब्दबोधानुपत्तिः स्यात्। एवं तृतीय विषये तृतीयः यः पक्षः तेषां वर्तते पूर्ववर्णानुभवजन्य संस्कार सदृचीन चरमवर्णानुभवः। अनेन तु पदप्रत्यक्षोत्पत्तिः भवितुमर्हति। किन्तु कारणं किमस्ति? येन क्रमेण अनुभवः भवति तेनैव क्रमेण संस्कार स्थितिः अपि भवति इति तादृशः तत्र स्वरूपं नास्ति। कदाचित् भिन्ना स्थितिः अपि भवति। यद्यपि विषम वर्ण विषये तत्र पद प्रत्यक्षोपपत्तौ न काचित् हानि, किन्तु यदा समान स्वरूप वर्ण स्वरूप शब्दाः एवं रूपाः सन्ति तत्र अनर्थक्यं स्यात्। यथा रसः, तो रस इति शब्दः सर इति शब्दः उभयत्र सकारः रकारः इति वर्णद्वयम्। एवं नदी शब्दः दीन शब्दः, तत्रापि वर्णस्य स्थितिः समाना भवति। कदाचित् तत्र रेफः अग्रे भवति, कदाचित् सकारः अग्रे भवति। रस इत्यत्र यदा सकारः अग्रे तदा सरः इति, यदा तत्र रकारः अग्रे भवति तदा रसः इति, एवं रूपेण तत्र स्वरूपं जायते। तथैव स्थितिः नदी दीन इत्यत्र वर्तते। एवं भूताः अनेके शब्दाः सन्ति। तत्र कदाचित् रकारस्य अनन्तरं सकारः श्रूयेत, कदाचित् सकारस्य अनन्तरं रकारः तत्र ज्ञायेत। एवं तत्र अर्थानुपत्तिः स्यात्। यतोहि सरशब्दः भिन्नार्थस्य वाचकः, रसशब्दस्य भिन्नार्थस्य वाचकः। फलतः उभयत्र स्थितिः भिन्नः स्यात्। अतः एतत् न समीचीनम्। अतएव चेत् इत्थमुच्यते तथा भवितुमर्हति, तर्हि भवतां पक्षे वर्णाः कीदृशाः उत्पत्तिविनाशिशालिनः सन्ति। तर्हि वर्णसमुदायरूप तस्य पदस्य मनुष्यवादिवत् भेदः स्यात् तेषां। तर्हि एकः पक्षः भवति, तत्र भाष्ये कथितं वर्तते
एक इंद्र शब्द शतुकृते प्रादुर्भूतः युगपत् सर्वेषु यागेषु अंगं भवति। तो एकः एव शब्दः यदा भिन्ना भिन्ना भवति तो एकः शब्दः इति कथनं यद् भाष्यकारस्य वर्तते तत्तेन विरोधः स्यात्। अस्माद् हेतोः अयं पक्षः समीचीनः नास्ति। फलतः अस्माकं यः स्फोटपक्षः, स्फोटपक्षे तत्र तावत् मध्यमानादव्यङ्गः वैखरीनादेन तत्र मध्यमानादः उत्साहितः भवति, मध्यमानादेन तत्र स्फोटस्य तत्र व्यञ्जनं भवति। एवं रूपेण तत्र यः स्फोटः अस्माभिः स्वीकृतः भवति स एव वाचकः भवति। अतएव कैयटः कथयति तत्र अर्थ प्रतिपत्य विशेष प्रसंगात् तद व्यतिरिक्त स्फोटः नादाभिव्यङ्ग्यः वाचकः एवं रूपेण तत्र प्रतिपादितं। सः कथयति स्फोटस्य मुख्यं स्वरूपं तत्र वाक्यपदीये ब्रह्मकाण्डे सम्यक्तया प्रतिपादितं वर्तते। भाष्ये अत्र येन उच्चारितेन अत्र उच्चारितेन यः शब्दः तस्य अभिव्यक्तेन उत्पादनेन वा एवं अर्थः नास्ति अपितु प्रकाशितेन, अर्थात अभिव्यङ्ग्येन उच्चारितेन प्रकाशितेन शासनालाङ्गूल ककुद विषाणीनां संप्रत्ययः भवति। अर्थात यस्य शब्दस्य वैखरी ध्वनिना उच्चारणं भवति तेन शब्देन यः अभिव्यङ्ग्यः स्फोटः शब्दात्मकः तेन एव शब्देन शासनादिमत् प्राणिनां संप्रत्ययः होति इति तात्पर्यम्। एवमेव नागेशभट्टेनापि तत्र सम्यक्तया उद्योते प्रतिपादितम् इति एकः पक्षः। लोके जनाः स्फोट शब्द विषये किमपि न जानन्ति। सामान्यः जनाः ये तत्र अध्येतारः सन्ति, ये च विद्वांसः सन्ति ते जानन्ति एव। स्फोट विषये भी जानन्ति। नैयायिकानां यः सिद्धान्तः, मीमांसकानां यः सिद्धान्तः। मीमांसकाः यद्यपि स्फोटं स्वीकुर्वन्ति किन्तु मीमांसकानां मते तत्र अक्षराणि एव सन्ति। तत्र अक्षरसमूहः पदं, पदसमूहो वाक्यम्, अक्षरेणैव सर्वस्य ज्ञानसम्भवात् पृथक्तया स्फोटस्य स्वीकारस्य आवश्यकता नास्ति इति ते प्रतिपादयन्ति। विशेषतः अयं विषयः प्रकरणपञ्चिकायां महामुपाध्याय शालिकनाथेन तत्र सम्यक्तया प्रतिपादितं वर्तते, तत्र द्रष्टव्यम्। अत्र द्वितीयः पक्षः यः वर्तते ध्वनिरूपः शब्दः, ध्वनिशब्दः। लोके प्रायः ध्वनिमेव शब्दत्वेन सर्वे स्वीकुर्वन्ति। अतएव भाष्यकारः लोकप्रसिद्धमपि शब्दं दर्शयति। अथवा प्रतीत पदार्थकः लोके ध्वनिः, अर्थात येन ध्वनिना पदार्थः प्रतीयते ज्ञायते सः ध्वनिः शब्दः इति लोके। लोके इति कथनेन यद्यपि सामान्यतया लोकप्रसिद्धिः एतादृशी वर्तते, यद्यपि लोकविषयेपि तादृशी प्रसिद्धिः अस्ति न वा इति विषये यदा सम्यक्तया विचारयामः तदा तत्र स्फोटस्यैव ज्ञानं भवति। कथं? अयमपि विचारण विषयः वर्तते। यथा कश्चन कमपि शब्दम् उच्चारयति, कश्चन शृणोति, पुनः सः पृच्छति अहं किम् उच्चारितवान्, सः तमेव शब्दं तं श्रावयति। तो सः शब्दः तेन श्रुतः, श्रवणे तत्र उच्चारणे सति श्रवणेपि तत्र चेत् स्फोटात्मकस्य शब्दस्य तत्र ज्ञानं तस्मिन् न स्यात्, तर्हि स अयं शब्दः तेन एतादृश उच्यते इति ज्ञानं न भवितुमर्हति। यतो हि स्फोटस्य स्वरूपं यथा पूर्वम् अस्माभिः प्रतिपादितं, यत् स्फोटः यः भवति सः यदा वयं तत्र वैखरीं ध्वनिं कुर्मः तेन मध्यमा नादा उत्साहितः भवति।
मध्यमानादेन तत्र स्फोटस्य व्यञ्जनं भवति इति तत्र प्रक्रिया वर्तते। यः कश्चन स्वयमेव या उच्चारयिता वर्तते यदा वर्णम् उच्चारयति तदा तत्र उच्चारणमपि द्विविधं जायते। एकं सूक्ष्मोच्चारणम्, एकं तत्र परश्रुतिगोचरम् उच्चारणम्। तर्हि सूक्ष्म उच्चारणं तु स्वतः एव भवति, सः एव मध्यमानादः। मध्यमानादः कः? यः परश्रुतिगोचरोच्चारणं नास्ति, मानसिकोच्चारणम् इति वक्तुम् अपि शक्यते। तदनन्तरमेव तत्र परश्रुतिगोचरोच्चारणं भवति। यदा मनसा तस्य शब्दस्य ग्रहणं न भवति चेत् तर्हि वैखरी ध्वनिनामपि उच्चारणं न भवितुमर्हति इति प्रतीयते। अतएव भवन्तः विचारयन्ति पूर्वम् अनन्तरं ब्रुवन्ति इति तत्र रीतिः वर्तते। अनुभवः तत्र प्रमाणं वर्तते तस्मिन् विषये। एवमेव यदा श्रोता तत्र कमपि वैखरीं ध्वनिं शृणोति तर्हि ध्वनिं श्रुत्वा तस्य यः मध्यमानादः स उत्साहितः भवति। अर्थात् सोऽपि तं शब्दं तत्र आकर्ण्य तत्र सूक्ष्मोच्चारणं विधाय स्फोटं गृह्णाति शब्दरूपेण, तेन तस्य ज्ञानं भवति। इयं प्रक्रिया एवं भूता सूक्ष्मा शीघ्रा च भवति। इत्थं न प्रतीयते यत् श्रवणानन्तरं स्फोटस्य व्यञ्जनं पूर्वं भवति अनन्तरं बोधः भवति, किन्तु प्रक्रिया स एव भवति। अत एव स्फोटस्य यथा तत्र कश्चन वर्तते यः तस्य फलस्य नाम न जानाति, किन्तु यदा भक्षयति तस्य स्वादं गृह्णाति, तथैव स्फोटस्य नाम कश्चन जानातु वा न वा जानातु, स्फोटस्य ग्रहणं तेन क्रियते एव। तदनन्तरमेव शब्द तत्र बोधः भवति तेन शब्देन स्फोटात्मकेन। एतादृशी प्रक्रिया वर्तते। किन्तु प्रसिद्धिः का वर्तते? शब्दं शृणोमि, शब्दं वदामि एवं रूपेण कृत्वा तत्र लोके ध्वनि रूपः एव शब्दः प्रसिद्धः वर्तते। अतएव तां प्रसिद्धिम् आदाय भगवान् भाष्यकारः वदति अथवा प्रतीत पदार्थकः लोके ध्वनि। अत्र विचारयामः प्रतीत पदार्थकः अत्र कः समासः? बहुव्रीहि समासः वर्तते, कर्मधारय समासः वर्तते। प्रतीतः पदार्थः अनेन इति प्रतीत पदार्थकः इति उच्यते। अर्थात प्रतीतः पदार्थः स्फोटात्मकः अनेन इति प्रतीत पदार्थकः ध्वनिः वैखरी नादः एव रूपेण शब्दः इति चेत् वक्तुमुच्यते, तदा वैखरी नादस्य ग्रहणं भवति। अथवा तत्र एवं अथवा प्रतीतश्चासौ पदार्थः इति प्रतीत पदार्थः इति एवं कर्मधारय समासः। अनन्तरं तत्र प्रतीत पदार्थ इति शब्दस्य तद्बोधके लक्षणां विधाय प्रतीत पदार्थकः बोधः इत्येवमपि ज्ञानं भवितुमर्हति। तत्र छायाकारः इत्थमेव प्रतिपादयति यत् अत्र कर्मधारय समासः प्रतीतः पदार्थ इति कर्मधारय एव स्वार्थे कन् तद्बोधके च लक्षणा ध्वनयः एव वर्णाः एवं रूपेण सः प्रतिपादयति। किन्तु एतस्य ग्रन्थस्य यः सम्पादकः रघुनाथशास्त्री सः कथयति यत् अत्र बहुव्रीहि समासः एव करणीयः। वस्तुतः प्रतीत पदार्थः प्रतीतः शब्दः प्रसिद्धार्थकः वर्तते। प्रतीतः प्रसिद्धः अर्थः पदार्थः इति प्रसिद्धार्थः यस्मात् इति बहुव्रीहि अत्र करणीयः वर्तते। एवं रूपेण एतेषां विचारः वर्तते। तो किमत्र करणीयः? यतोहि मतद्वयं समागतः। छायाकारः मन्यते अत्र प्रतीतः प्रतीतश्चासौ पदार्थः प्रतीतः अर्थात प्रसिद्धः पदार्थः तो प्रसिद्ध पदार्थ बोधकः ध्वनिः शब्दः एवं रूपेण स प्रतिपादयति। तत्र रघुनाथ शास्त्री सः तत्र प्रतीतः पदार्थः यस्मात् प्रतीतः प्रसिद्धः पदार्थः यस्मात् या येन एवं बहुव्रीहि समासं मन्यते। अत्र किं करणीयम्? यद्यपि रघुनाथ शास्त्री मते
विचारे एकः तत्र लाघवः लक्षण न स्वीकरणीया भवति तत्र अविधयैव तादृशस्य अर्थस्य प्राप्तिः भवति किन्तु छायाकारस्य मते लक्षण करणीया भवति तेन गौरवम् आगच्छति अनया रीत्या अत्र रघुनाथ शर्मणः मतं समीचीनं प्रतीयते किन्तु कदाचित् कर्मधारः समासः विक्रियते तदापि अर्थलाभः भवितुम् अर्हति किन्तु बहुव्रीहि समासः तत्र उचितः प्रतीयते अपि च प्रतीतः पदार्थः अनेन इति प्रतीत पदार्थः लोके ध्वनिः अनेन ध्वनि शब्दस्य स्फोटात्मक स्वरूपस्यापि ज्ञानं भवितुम् अर्हति ध्वन्यते अभिव्यज्यते अनेन इति ध्वनिः इति रूपेण यथा ध्वन्यालोककारः तेन रूपेण ध्वनि शब्दस्य स्फोट पर्यायत्वं स्वीकृतवान् तस्य प्रतीति भवतुम् अर्हेत् इति कृत्वा रघुनाथ शर्मणः मतं तया रीत्या समीचीनं न प्रतिहति अन्यथा तत्र यः येनोच्चारितेन इति कथनेन तत्र स्फोटस्य शब्दस्य रूपं यत् प्रतिपादितं भाष्यकारेण अथ च प्रतीत पदार्थ लोके ध्वनि इति रूपेण तादृश ध्वनि स्फोटात्मक रूपेण ध्वनेः ग्रहणं स्यात् चेत् तर्हि उभयोः कः भेदः एतस्य ज्ञानं भवितुमर्हति अतएव अत्र छायाकारः प्रतीतः चासु पदार्थः प्रतीतः प्रसिद्धः चासु पदार्थः इति प्रतीत पदार्थः प्रसिद्ध पदार्थः तस्य तत्र लक्षणा भवति बोधने तत्र प्रतीत पदार्थ प्रसिद्ध पदार्थ बोधकः ध्वनिः शब्दः एवं रूपेण ज्ञानं कर्तुं शक्यते तर्हि अनया रीत्या येन अभ्रान्त ज्ञानं स्यात् तो अभ्रान्त ज्ञानाय कृते अत्र बहु तत्र क्रमधारः समासः तत्र लक्षण विधातव्य तेन कश्चन दोषः न भवेत् अतएव अत्र स्वरूपत्रयम् उत्पादितं भाष्यकारेण पूर्वं तत्र विधि शब्दं कुरु अनन्तरं मा शब्दं कार्षिः इति प्रतिषेधः अनन्तरं तत्र प्रवृत्ति विषयता शब्दकारी अयं माणवाकः इति रूपत्रयम् अत्र प्रदत्तं वर्तते येन सम्यक्तया ज्ञानं स्यात् यत् ध्वन्यात्मकः एव वैखरी रूपः एव शब्दः वर्तते ध्वन्यात्मकानां वैखरी रूपः तेन अत्र शब्दं कुरु अनेन विधिः कथितः वर्तते शब्दं कुरु इति अर्थात् यदा ध्वनिं रूपं शब्दम् एव वयं स्वीकुर्मः तदैव शब्दं कुरु इति कथयामः एवं यदा तेन ध्वनिना अस्माकं कर्णयोः काचन कटुता प्रविष्टा भवति तदा मा शब्दं कार्षि इति तत्र ब्रूमः अनन्तरं तस्य विषये कमपि अन्यं कथयामश्चेत् तर्हि शब्दकारी अयं माणवकः इति वदामः अर्थात् सर्वत्र वयं ध्वनिम् एव कुर्मः शब्दं कुरिति कथनेन मा शब्दं कार्षीः इति विधि तत्र प्रतिषेधवाक्येन शब्दकारी अयं माणवकः इति प्रवृत्ति विषयक वाक्येन अनया रीत्या स्पष्टं भवति यत् ध्वनिः एव शब्दः लोके प्रसिद्धः वर्तते तो यतो हि लोक प्रसिद्धिर्बलीयसी इत्यपि कश्चन नियमः वर्तते यद्यपि शास्त्रे इत्थं नास्ति शास्त्रे लोक प्रसिद्धिर्बलीयसी इति केवलं संस्कारेषु वर्तते अन्यथा लोके प्रायः सर्वत्र भाषा शब्दाः प्रचलिताः सन्ति तेषामपि साधुत्वं स्यात् प्रातिपदिकसंज्ञा स्यात् सुबुत्पत्तिः स्यात् तत्रापि तादृशः प्रयोगः संस्कृते स्यात् तर्हि संस्कृतं सर्वम् असंस्कृतं स्यात् तो लोक प्रसिद्धिर्बलीयसी इत्यत्र केवलं संस्कारेषु एव स्वीक्रियते सर्वत्र न स्वीक्रियते विशेषतः शब्दशास्त्रे तु नैव स्वीक्रियते लोक प्रसिद्धि इति कथने तत्रैव स्वीकृतं स्यात् यदा साधु शब्दानां तादृशः प्रयोगः वर्तते अतएव अस्माकं तत्र सिद्धान्तः वर्तते तत्र प्रयुक्तानाम् आख्यानं न प्रयुक्तानां तो तत्र शास्त्रे येषां तादृशः प्रयोगः तत्र सत्काव्येषु यत्र तादृशः प्रयोगः एवं तत्र ये तत्र शिष्टाः सन्ति तो शिष्टानां ये प्रयोगाः
त एव मान्या भवन्ति इति अयम् अस्माकं वैयाकरणानां राद्धान्तः वर्तते। फलतः अत्र सामान्यरूपेण अस्माकं तत्र स्फोटात्मकः एव शब्दः। अत्र प्रश्नः भवितुमर्हति यत् स्फोटात्मकः शब्दः अपि प्रदर्शितः भाष्यकारेण, अपि च ध्वन्यात्मकः अपि शब्दः प्रदर्शितः भाष्यकारेण। तर्हि भाष्यकारस्य मते शब्दस्य स्वरूपं किमस्ति? प्रायः सर्वे कथयिष्यन्ति तत्र एतस्य निर्देशः नास्ति, अतः स्फोटात्मकः अपि शब्दः भवतु नाम ध्वन्यात्मकः अपि शब्दः भवतु नाम एवं रूपेण कश्चन विचारः तत्र भवितुमर्हति जनानां। किन्तु भाष्यकारः तपरः तत्कालस्य इति सूत्रे स्पष्टतया उभयोः भेदः तत्र कथितवान् भाष्यकारः। स्फोटः शब्दः ध्वनिः गुणः, स्फोटः शब्दः ध्वनिः गुणः इति स्पष्टतया भाष्यकारः प्रतिपादितवान्। तत्र तेन ज्ञायते ध्वनिस्फोटयोर्मध्ये व्यङ्ग्य-व्यञ्जकभावसम्बन्धः। ध्वनिस्फोटस्य व्यञ्जकः, ध्वनिः व्यङ्ग्यः एवमेव स्वरूपं वर्तते। किन्तु कदाचित् लोके तत्र अधिकस्य समीक्षणस्य सूक्ष्मस्य विवेचनस्य प्रवृत्तिर्न दृश्यते। लोके तत्र स्थूलस्वरूपस्यैव प्रसिद्धेः सत्त्वात् अस्मात् हेतोः यः तत्र शब्दस्य स्फोटात्मकस्य व्यञ्जकः ध्वनिः तत्रापि तादार्थे ताच्छाद्यम् इतिवत् स्फोटार्थे तत्र प्रयुक्ताया यः ध्वनिः स एव शब्दः इति तत्र कश्चन व्यवहारः लोके दर्शितः दृष्टः वर्तते। तत्तु अन्यत्। किन्तु शास्त्रे यत् युक्तियुक्तं भवति तदेव मन्यते। अतएव तत्र अन्यत्र लिखितं वर्तते यः तर्केण अनुसन्धत्ते सवेद नेतरः। तो तार्किकाः के भवन्ति, विद्वांसः भवन्ति। अस्मात् हेतोः विदुषां मते यत् स्वरूपं शास्त्रे प्रतिपादितं वर्तते तदेव शास्त्रे तत्र उपयुक्तं भवति, सम्माननीयं भवति। लोके तत्र विद्वांसः तथैव स्वीकुर्वन्ति, किन्तु सामान्याः जनाः यादृशं लोके प्रसिद्धं भवति तादृशेण स्वरूपं तस्य स्वीकुर्वन्ति। अग्रे तावत् अस्माभिः पूर्वम् उक्तमासीत् यत् प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते। तो व्याकरणशास्त्रस्य किं प्रयोजनम् इति विषये कैयटः नागेशश्च स्वयमेव प्रतिपादितवन्तौ यत् व्याकरणस्य साक्षात् प्रयोजनं शब्दानुशासनम् इति पूर्वं तैः कथितमासीत्। तत्र कैयटः लिखति पूर्वमेव तत्र भाष्यकारः विवरणकारत्वात् व्याकरणस्य साक्षात् प्रयोजनमाह। एवमेव तत्र विद्योतकारः अपि तथैव कथयति प्रवृत्तेः प्ररोचक प्रयोजन प्रतिपत्ति श्रवणात् व्यवहिते स्वर्गादिषु अनाशना साक्षात् प्रयोजनं षद्व्युत्पत्ति लक्षणं वदति भाष्यकारः एवं रूपेण न तत्र आगेशः वदति। तर्हि व्याकरणशास्त्रस्य प्रयोजनं कथितम् किं? शब्दानुशासनं, शब्दानाम् अनुशासनम् अर्थात् शब्दानाम् अनुशासनानां प्रकृति प्रत्यय रूपेण ज्ञानम्। एतदेव प्रयोजनं शास्त्र व्याकरणस्य भवति। अतएव व्याक्रियन्ते व्युत्पाद्यन्ते शब्दाः अनेन तद् व्याकरणम् इति व्याकरणशब्दस्य व्युत्पत्तिरपि आगच्छति। तर्हि पुनः अत्र यः प्रश्नः भवति कानि पुनः शब्दानुशासनस्य प्रयोजनानि? तो अत्र व्याकरणस्य प्रयोजनं नास्ति। कदाचित् कथयन्ति लोके जनाः व्याकरणाध्ययनस्य किं प्रयोजनं? तदा लोके कथयन्ति रक्षोहादीनि प्रयोजनानि सन्ति। वस्तुतः एतानि प्रयोजनानि व्याकरणाध्ययनस्य न सन्ति।
अपितु शब्दानुशासनस्य प्रयोजनानि सन्ति। अतएव भगवान् भाष्यकारः कथयति कानि पुनः पुनः इति कथनेन तत्र व्याकरणस्य प्रयोजनत्वं न तत्र न दर्श्यते, अपितु शब्दानुशासनस्य प्रयोजनानि दर्श्यन्ते। अतएव कानि पुनः शब्दानुशासनस्य प्रयोजनानि इत्येव उक्तं वर्तते। अत्र प्रयोजनानां कथनस्य का आवश्यकता? भवतूनां व्याकरणाध्यस्य प्रयोजन शब्दानुशासनं वर्तते। अग्रे भाष्यकारः स्वयमेव कथयिष्यन्ति ब्राह्मणेन निष्कारणो धर्मः षडंगो वेदो ध्येयो ज्ञेयश्चेत्। तर्हि यदा निष्कारणः धर्मः इति कथितः वर्तते तर्हि प्रयोजनं विनैव इति अस्माकं कर्तव्यम् इति कृत्वा तत्र यथा वेदानाम् अध्ययनं विधीयते ब्राह्मणैः तथैव वेदाङ्गानामपि अध्ययनं विधीयते। तत् किमपि कारणं भवतु चेत् तदैव अध्ययनं करणीयम् इति तु नास्ति, इति परम्परायामपि विद्यते। फलतः अत्र प्रयोजनानां कथनस्य आवश्यकता नास्ति इति अपि काचन जिज्ञासा भवितुमर्हति। तो अत्र अपि च अस्माकं गीतायां निष्काम कर्मयोगः अपि कथितः वर्तते। अतएव तत्र केवलं यथा अस्माकं सर्वाणि कर्माणि भगवत्प्रीत्यर्थं भवन्ति चेत् तर्हि निष्काम कर्मयोगः सिद्ध्यति। एवमेव अध्ययनम् अस्माकमपि केवलं तत्र एतत् कर्म विधानं मम कर्तव्यमिति कृत्वा तादृशं कर्म अस्माभिः क्रियते चेत् तर्हि तदापि निष्कर्म कर्मयोगः भवति इति कृत्वा अत्र एतेषां प्रयोजनानां तत्र कथनम् उचितं नास्ति। तर्हि कथम् एतत् प्रयोजनं कथितं वर्तते? तत्रोच्यते अत्र ये तत्र साधारणाः जनाः सन्ति सर्वेषां कर्मसु प्रवृत्ति प्रयोजनं विनैव न भवितुमर्हति। यतो हि सर्वे तत्र केचन राजसा भवन्ति, केचन तामसा भवन्ति, केचन सात्विका भवन्ति। ये अत्यन्तसात्विकाः भगवन्निष्ठाः आचारपरायणाः किमपि न वाञ्छन्ति, सर्वथा सर्वत्र भगवत् कृपया एव सर्वं लभ्यते इति ते विश्वसन्ति इति कृत्वा तेषां तादृशी स्थितिः भवति। किन्तु ते साधारणा जनाः तेषां तादृशी प्रतीतिर्न भवति। अतएव प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्धते इति रीत्या तेषां शास्त्रग्रहणे शास्त्र अध्ययने प्रवृत्तिरेव न स्यात् इति कृत्वा एतानि प्रयोजनानि शब्दानुशासनस्य कथितानि भाष्यकारेण। अतएव अत्र लिखितं वर्तते तत्र प्रयोजनविषये तत्र शब्दानुशासनस्य प्रयोजनानि कानि सन्ति इति जिज्ञासा भवति। अत्रापि प्रयोजनानि इति रूपेण अत्र बहुवचनं वर्तते। अग्रे भाष्यकारः तस्य उत्तरं ददाति रक्षोः गमलघ्व सन्देहाः प्रयोजनम्। अत्र रक्षा च तत्र ऊहश्च आगमश्च लघु च असन्देहश्च इति रक्षागमलघ्व सन्देहाः इति इतरेतर द्वन्द्व समासः। अनन्तरं तत्र लिखितं वर्तते प्रयोजनम् इति। यथा तत्र प्रश्नः भवति कानि प्रयोजनानि, कानि पुनः शब्दानुशासनस्य प्रयोजनानि। अत्र प्रयोजनानि इति बहुवचनम्। उत्तरं वर्तते प्रयोजनम् इति कथम्? अत्रापि तत्र लेखनीयमासीत् रक्षोः गमलघ्व सन्देहाः प्रयोजनानि। यतो हि प्रयोजन शब्दः नपुंसकलिङ्गः भावल्युडन्तः, तत्र कर्णल्युडन्तः कर्मल्युडन्तः, तत्र नपुंसकलिङ्गः पुल्लिङ्गोऽपि भवितुमर्हति, किन्तु भावल्युडन्तः नपुंसकलिङ्गः एव भवति इति कृत्वा प्रयोजनानि वक्तुं सामान्यरूपेण तत्र शक्यते। पुनः कथम् अत्र प्रयोजनम् इति एकवचनं कृतं वर्तते? वस्तुतः अत्र प्रयोजन शब्देपि एकशेषः वर्तते।
प्रयोजनाच प्रयोजनश्च प्रयोजनश्च प्रयोजनं च प्रयोजनश्च एवं रूपेण तत्र येषां विग्रहः भवति। अनन्तरं तत्र द्वन्द्वसमासः, द्वन्द्वस्य अपवादाय भवति एकशेषः, तेन एकशेषः भवति। अत्रापि बहुत्वविवक्षां यदि बहुवचनं भवति किन्तु नपुंसकमनुपंसकेन एकवचनासंज्ञतरस्याम् इति सूत्रेण अत्र एकवद्भावः भवति विकल्पेन। तदा एकवद्भावात् तत्र एकवचनमपि भवति, पक्षे तत्र बहुवचनमपि भवति। अतएव भाष्यकारः प्रश्ने बहुवचनम् उत्तरे च एकवचनं प्रदर्शितं वर्तते इति एतस्य तात्पर्यमस्ति। अत्र प्रयोजन शब्द विषये कश्चन विचारः भवति। प्रयुज्यते अनेन इति प्रयोजनं, प्रयुज्यते यत् तत् प्रयोजनं, प्रयुज्यते इति प्रयोजनं, प्रयोजयति इति प्रयोजनः। अर्थात् अत्र प्रयोजन शब्दः यः आगम विषयकः वर्तते सः प्रयोजकः भवति, प्रयोजनं न भवति। कथम् इति तत्र आगम विषये एव एतस्य सम्यक् व्याख्यानं भविष्यति। तो अत्र रक्षोः गमलघ्व सन्देहाः प्रयोजनम् इति विषये तत्र तु उक्तमेव वर्तते। अनन्तरं तत्र एकैकस्य व्याख्यानं भाष्यकारेण कृतं। तादृशमेव विचारः अस्माभिः अपि क्रियते। रक्षार्थं वेदानाम् अध्येयं व्याकरणं लोपागम वर्ण विकारज्ञो हि सम्यक् वेदान् पालयिष्यति इति। पूर्वं तु अयमेव विचारः करणीयः, रक्षार्थं वेदानाम् अध्येयं व्याकरणम्। अत्र व्याकरणमिति कथं कथितवान् भाष्यकारः? यदा व्याकरण साक्षात् प्रयोजनं शब्दानुशासनं तत्र कथितवान्। अद्य च यः प्रश्नः भाष्यकारेण कृतः सः वर्तते कानि पुनः शब्दानुशासनस्य प्रयोजनानि। तर्हि अत्रापि कथनीयं स्यात् रक्षार्थं वेदानाम् अध्येयं शब्दानुशासनं कथं व्याकरणम् इति तत्र कथितवान् भाष्यकारः इत्यपि प्रश्नः कश्चन भवितुमर्हति। वस्तुतः शब्दानुशासनं यद्यपि तत्र तस्य स्वरूपं शब्दानां प्रकृतिप्रत्ययेन ज्ञानम् इत्यभवति। शब्दाः अनुशिष्यन्ते अनेन इति शब्दानुशासनं यदा इयं व्युत्पत्तिः क्रियते, अनुशिष्यते इति अनुशासनं शब्दानाम् अनुशासनम् इति शब्दानुशासनम् इति कथनेन तत्र तावत् तादृशं शब्दानाम् अनुशासनं प्रतिपत्तिरूपेण ज्ञानम् इति अर्थः भवति। किन्तु शब्दाः अनुशिष्यन्ते अनेन तत्शब्दानुशासनं यदा इयं व्युत्पत्तिः क्रियते तदा शब्दानुशासनस्य व्याकरणम् इति अपरः अर्थोऽपि भवितुम् अर्हति इति कृत्वा भाष्यकारेण तादृशं शब्दानुशासनस्य स्वरूपमादाय तत्पर्यायत्वेन व्याकरणशब्दस्य प्रयोगं कृतवान्। रक्षार्थानां वेदानाम् अध्येयं व्याकरणम् एव रूपेण। तो कथं वेदानां रक्षा व्याकरण अध्ययन भवितुमर्हति? तदा कथयति लोपागम वर्ण विकारज्ञो हि सम्यक् वेदान् पालयिष्यति इति। यः लोप विषये सम्यक् जानाति, आगम विषये सम्यक् जानाति, वर्ण विकार विषये सम्यक् जानाति, स एव वेदान् सम्यक् पालयिष्यति। सम्यक् इति कथनं भवति? सम्यक् तात्पर्यं किं भवति? सम्यक् इति तात्पर्यं भवति यत् तद् व्यतिरिक्तं यत् किमपि वर्तते कल्मषं तन्न स्वीकरोति इत्यर्थः। एतस्मिन् विषये भूयान् विचारः वर्तते। तत्सर्वं तत्र यथामति कथयिष्यामि।
तत्र लोके किं वर्तते? तो लोके तत्र लोपादि अदृष्टम वेदे च दृष्टम भवति। यथा प्रयोगः कश्चन वर्तते, तत्र पुत्रासो यत्र पितरो भवन्ति, एकः मन्त्रः वर्तते। पुत्रासो यत्र पितरो भवन्ति, तत्र भद्रसूक्ते प्रायः सर्वे विद्वांसाः वैदिकाः पंडिताः पठन्ति। पुत्रासः इति पुत्रासः कथं स्यात्? तत् यः कश्चन केवलं लौकिकं व्याकरणं जानाति तत्र संशोधनं विधास्यति। पुत्रासः इति कुत्रापि न भवति, पुत्राः इति भवति। तो पुत्राः यत्र पितरो भवन्ति एवं रूपेण तत्र पाठं तत्र संशोधयेत् सः। तर्हि किं स्यात्? तस्य वेदस्य शरीरस्य हानिः स्यात्। एवं अनेके एवं भूताः प्रयोगाः। यथा करति इति प्रयोगः भवति वेदे, बहुत्र करति इति क्रियापदस्य प्रयोगः दृष्टः वर्तते। तत्र कश्चन यः केवलं लौकिक संस्कृतम् एव जानाति, करति इति कुत्रापि प्रयोगः न भवति, करोति इति भवति। तो करोति तत्र करणीयं, करति इति कथं तत्र प्रयुक्तं वर्तते वेदे? तत्र मन्ये वैदिकाः अपि ये तत्र ऋषयः सन्ति तेषु व्याकरणस्य ज्ञानं नासीत्, तदेव करति इति प्रयोगं कृतवन्तः सन्ति। इति रूपेण तत्र तादृशी काचन कलुषिता बुद्धिः स्यात्, तत्रापि सः कल्मषं कुर्यात् इति कृत्वा अत्र कथितं वर्तते रक्षार्थं वेदानाम् अध्येयं व्याकरणम्। यतोहि व्याकरणे तत्र लेट् लकारे करति इति रूपं भवति। भवन्तः जानन्तु, लेट् लकारस्य प्रथम पुरुषस्य एकवचनस्य 18 रूपाणि भवन्ति। तत्र करति अपि एकं रूपं वर्तते। एवं रूपेण तादृशी स्थितिः भवति। अतएव कथयन्ति तत्र प्रदीपः कारः कथयति, लोके लोपादि अदृष्टं वेदे दृष्ट्वा भ्राम्येत अवैयाकरणः। वैयाकरणस्तु न भ्रमति, वेदार्थं चाध्यवस्यति। तो वैयाकरणः कथं न भ्रमति? यतो हि यः वैयाकरणः सः न केवलं लौकिक शब्दानाम् एव विषये व्याकरण सिद्धान्तान् जानाति, अपितु वैदिक शब्द विषयेपि ये सिद्धान्ताः प्रसिद्धाः सन्ति तान् अपि सम्यक् जानाति। तो सः जानाति यत् पुत्रासः इत्यपि भवति, पुत्रः इत्यपि भवति। आज जसेर तत्र सूत्रं वर्तते, तो तत्र सः असुगागमं करोति, तो तेन पुत्रासः इति रूपं सिद्ध्यति, लेट् लकारे करति इति रूपं सिद्ध्यति। अतएव अत्र उदाहरणं कैयटेन दत्तं वर्तते, लोपागमयोरुदाहरणं देवा अद्रुह इति। तो दुह धातुः वर्तते। दुह धातु दुह दोहने, दोग्धि दुग्धा दुहन्ति इति रूपं भवति तस्य। तो दुह धातोः लङ् लकारे अडागमे आ दुह तत्र झी प्रत्ययः लकारस्य स्थाने आ दुह झी। या झी इत्यस्य आत्मनेपदे तत्र यतो हि दुह धातुः तत्र उभयपदी वर्तते, आत्मनेपदे तत्र झ इत्यस्थाने आत्मनेपदे श्वनतः इत्यनेन अत आदेशः भवति। तो तेन अदुह अत इति अवस्था भवति। एतस्याम् अवस्थायां शप् प्रत्ययः शपः लुक् भवति, यतो हि अयं धातुः तत्र अदादिगणे पठितः। अनन्तरम् एकं सूत्रं वर्तते, लोपस्थ आत्मनेपदेषु इति सूत्रेण तत् तकारस्य लोपः भवति। तर्हि आदुह अ इति भवति। आदुह आ, यतो हि आ इति भवति किन्तु अकारः हकारे सम्मिल्यते, आदुह अ इति भवति। अनन्तरं तत्र एकं सूत्रं वर्तते, बहुलं छन्दसि तेन अत्र रुडागमः भवति। तो रुडागमे सति तत्र रुडागमः कस्य भवति? तत्र झस्य रुडागमः भवति। तर्हि अग्रे तिष्ठति। तो अग्रे भवति अर्थात् आदुह
रूट अ इति भवति। रूढायां केवलं रकारः अवशिष्यते, उकारष्टकारस्य लोपः भवति अनुबन्धत्वात्। अद्रुह अ इति अतोगुणिते पररूपे सति अदुह इति रूपं सिद्ध्यति। एवं अत्र अद्रुह इति अत्र लोपः भवति तकारस्य, लोपस्तात्पर्यपि तस्यापि उदाहरणम् अदुह इति भवति। अपि च अत्र रूढागमः अपि भवति, अतः आगमस्यापि उदाहरणम् एतत् भवति। तो लोपागमयोः उदाहरणं देवा अदुर्ह इति भवति, पक्षे अदुहत इति रूपं जायते। एवं वर्णविकारस्य उदाहरणं वर्तते उद्ग्राभं निग्राभं च। एकः तत्र मन्त्रः वर्तते विवाहस्य, तत्र गृभ्णामि ते सौभगाय, तत्र एका पंक्तिः वर्तते। तो गृभ्णाम इति रूपं भवति, लोके गृह्णामि इति रूपं वर्तते। एवं तत्र अत्र उत्पूर्व ग्रह धातोः तत्र णबुल प्रत्यय कृते सति उत्ग्राहं निग्राहम् इति रूपं निष्पद्यते। किन्तु अत्र किं स्यात्, अत्र हकारस्य स्थाने भकारस्य एकं सूत्रं वर्तते ह्रीगृहोर्भश्छन्दसि। ह्रीगृहोर्भश्छन्दसि इति सूत्रेण हकारस्य स्थाने भकारे कृते उद्ग्राभं निग्राभं च इति स्यात्। एवं गृभ्णामि इति सर्वे गृह्णामि इत्यत्र हकारस्य स्थाने भकारे सति गृभ्णामि इति स्यात्। इत्थम् अत्र वर्णविकारे सति अत्र इत्थं भवति। एवमेव जभार इति रूपं भवति। जहार इति ह्री धातोः, यतो ह्री गृहोर्भश्छन्दसि सूत्रमस्ति। ह्री धातोः हकारस्य ग्रह धातोर्हकारस्य स्थाने बकार भवति। तत्र यद्यपि इत्थं वर्तते ह्री गृहोर्भश्छन्दसि इति सूत्रेण ह्री इत्यस्य स्थाने ग्रह इत्यस्य स्थाने भकार भवति इति कृत्वा भकारः कुत्र स्यात्, अन्ते स्यात्। तत्र ह्री इत्यत्र ऋकारस्य स्थाने भकारः स्यात्, कथं जभार इति रूपं स्यात् इति कृत्वा अत्र वार्तिककारः कथयति हस्येति वक्तव्यम्। अर्थात् अयं यः भकारादेशः सः हकारस्यैव स्थाने भवति, अन्यत्र भवति इति कृत्वा तत्र जभार इति रूपं निष्पद्यते। तो अत्र तो एवं वर्ण विकारस्य विषये एतादृशं प्रतिपादनं वर्तते। तो इत्थं यः लोप विषये जानाति, आगम विषये जानाति, एवं तत्र वर्ण विकार विषये जानाति, स एव वेदानां रक्षां कर्तुमर्हति। अन्यथा वेदेपि तत्र भिन्नतया प्रतिपादनं कुर्यात्। वेदस्य यत् स्वरूपं वर्तते तस्य हानिः स्यात्। अतः न केवलं तत्र लौकिकम् एव व्याकरणम् अध्येतव्यम्, अपि तु वैदिकम् अपि व्याकरणम् अध्येतव्यं। तदैव समीचीनता शास्त्रे भवितुमर्हेत्। यद्यपि काशिकादि पठने तत्र लौकिक वैदिक उभयोः ज्ञानं भवति, किन्तु सिद्धान्त कौमुद्याः अध्ययने प्रायः जनाः केवलं लौकिकं व्याकरणं तत्र पठन्ति। यद् वैदिकं व्याकरणं पृथक्तया तत्र वर्तते, वैदिक व्याकरणं तत्र तस्यापि अध्ययनं सर्वैः करणीयं। तदेव तत्र वेदाध्ययनस्य यत् तत्र व्याकरणाध्ययनस्य यत् मुख्यं प्रयोजनं वर्तते, रक्षार्थं वेदानाम् अध्ययनं, तस्य पूर्णता भवितुमर्हति। तो एवं भूतः विचारः तत्र तावत् मुख्यतया प्रदर्शितः वर्तते व्याकरणाध्ययनस्य। द्वितीयं प्रयोजनं वर्तते ऊहा खल्वपि। ऊहा इत्यस्य किं तात्पर्यम्? तत्र वेदाध्ययनस्य यानि प्रयोजनानि सन्ति ततेषु प्रयोजनेषु मुख्यं प्रयोजनं वर्तते यागविधानम्। अतएव वेदे कथितं यज्ञो वै श्रेष्ठतमं कर्म।
श्रेष्ठतमाय कर्मणे इति वेदेपि तादृशः प्रयोगः भवति। तो श्रेष्ठतमाय कर्मणे यज्ञ इत्यर्थः। तत्र याग विषयिणी या चर्चा वर्तते, व्याकरणं विना सा चर्चा तत्र अर्थाय भवति। कथं? प्रायः संकल्पः क्रियते पूर्वं, तत्र संकल्पस्यैव हानि स्यात्, व्याकरण ज्ञानं चेन्न वर्तते। सर्वत्र ऊहा करणीया भवति, एतद् गोत्रोत्पन्नः इत्यादि रूपेण। अपि च तत्र एवं भूताः, तत्र प्रकृतियागः विकृतियागः एवं रूपेण तत्र स्वरूपं भवति। तत्र प्रकृतियागः कः भवति? यः मुख्यः यागः, सः प्रकृतियागः भवति। तद् भिन्नः तद् स्वरूपवर्ती यः यागः, सः तत्र विकृतियागः भवति। प्रकृतियागे सर्वासां क्रियाणां यागक्रियाणां तत्तन्मन्त्राः उपदिष्टाः भवन्ति। तत्र विधिवाक्यं तादृशम् उपदिष्टं भवति इति प्रायः श्रौत सूत्रेषु तत्र गृह्यसूत्रेषु, गृह्यकार्यविषये तत्र गृह्यसूत्रेषु तादृशं स्वरूपं सृष्टं वर्तते। अपि च तत्र श्रौतयागे विषये श्रौतसूत्रेषु तत्र सम्यक्तया प्रतिपादनं भवति। तो तत्र कीदृशं स्वरूपं वर्तते इति एतस्य स्वरूपं भगवान् भाष्यकारः उपादयति। न सर्वैर्लिङ्गै न च सर्वाभिर्विभक्तिर्वेदे मन्त्राः निगदिताः, ते चावश्यं यज्ञगतेन यथार्थं विपरिणमयितव्याः, तन्ना वैयाकरणः शक्नोति यथार्थं विपरिणमयितुं, तस्मादध्येयं व्याकरणम्। अर्थात ये प्रकृति मंत्राः सन्ति अथवा प्रकृति वाक्यानि यानि सन्ति, तानि वाक्यानि सर्वैः लिङ्गैः सर्वाभिः विभक्तिभिः तत्र दर्शिताः भवन्ति, ते मंत्राः अथवा च तानि वाक्यानि। किन्तु अन्येषां विधीनां कृते ते मंत्राः सर्वैः लिङ्गैः सर्वाभिः विभक्तिः तत्र न कथिताः भवन्ति। किन्तु यदा यागः भवति तत्र तेषामपि सर्वेषाम् आवश्यकता भवति। तत्र यः यज्ञगतः पुरुषः ऋत्विक् वर्तते अथवा आचार्यः भवति, सः यथार्थं तेषां मन्त्राणां विपरिणमनं तैः ताभिः विभक्तिभिः तैश्च वचनैः करोति, येषां तादृशानां मन्त्राणाम् आवश्यकता भवति। अत्र यदा यज्ञगतेन ऋत्विजा आचार्येण वा यथा यथं ते तत्र विपरिणमिताः भवन्ति, विपरिणमितव्याः भवन्ति, तत्र कश्चन यः अवैयाकरणः वर्तते, यः केवलं मन्त्रं कण्ठीकृतवान्, क्रियामपि कण्ठीकृतवान्, तो तत्र ये तत्र प्रकृतयागाः भवन्ति तेषां तु अनुष्ठानं स कर्तुं शक्नुयात्। किन्तु ये विकृतयागाः सन्ति, यत्र विभक्तिभिः वचनैश्च विपरिणमनं करणीयं भवति, तत्सर्वं सः कर्तुं न शक्नुयात्। तस्य तादृशं विधानमपि न भवितुमर्हति इति कृत्वा तत्र तादृशज्ञानाय व्याकरणस्य अध्ययनं करणीयम्। अत्र कैयटः एतस्य विषये वदति, इह यस्मिन् यागे इति कर्तव्यतोपदिष्टा यागान्तरेण उपजीव्यते सा प्रकृति। प्रकृतियागः कः, विकृतियागः कः, एतस्य स्वरूपम् अत्र कल्पयति। यस्मिन् यागे इति कर्तव्यता, इति कर्तव्य इति इत्थं करणीयम् इति या विधिः, यः विधिः, सा इति कर्तव्यता कथ्यते। तो उपदिष्टा सा विधिः, सः विधिः सम्यक्तया उपदिष्टः वर्तते। किन्तु तेनैव विधिना यदा अन्यस्य यागस्य करणीयस्य आवश्यकता भवति चेत् तस्य कृते सः प्रकृतियागः उपजीव्यं भवति। तो उपजीव्यं भवति प्रकृतियागः, उपजीवकं भवति विकृतियागः।
तो विकृत यागे एव तत्र तावत् तत्र विपरिणमनं करणीयं भवति। तो अत एकः नियमः मीमांसकानां वर्तते, प्रकृतिवद् विकृतिः कर्तव्या। तो अयं नियमः यः मीमांसकैः व्यवस्थापितः तेन न्यायेन प्रकृति प्रत्यादीनाम् ऊहं वैयाकरणः सम्यक् कर्तुं शक्नोति, अवैयाकरणः न तत्र कर्तुं शक्नोति। यथा एकः मन्त्रः वर्तते, अग्नये त्वा जुष्टं निर्वपामि। अग्नये त्वा जुष्टं निर्वपामि इति मन्त्रः आगतः। तो अनेन यदा अग्नये तत्र जुष्टं निर्वपनं करणीयं तर्हि अनेन मन्त्रेण तत्र निर्वापः क्रियते। किन्तु तत्रैव एकः विधिः कथितः, शौर्यं चरुं निर्वपेत् ब्रह्मवर्चस्कामः। अर्थात सूर्यम उद्देश्य ब्रह्मवर्चस्कामः सूर्यम उद्देश्य चरुं निर्वपेत्। एतस्य मन्त्रः नास्ति, तर्हि मन्त्रस्य ऊहा करणीया भवति। तत्र यः वैयाकरणः तथा पश्यति अग्नेये इत्यत्र चतुर्थी विभक्ति वर्तते। तो सूर्य शब्द से चतुर्थी विभक्तौ किं रूपं स्यात् तर्हि उच्यते सूर्याय। अत्र त्वा इति वक्तुं वर्तते, तत्रापि त्वा इति करोतु। जुष्टं तत्र तत्रापि जुष्टं करोतु। निर्वपामि तत्रापि वर्तते, अत्रापि निर्वपामि इति करोतु। अनया रीत्या सूर्याय त्वा जुष्टं निर्वपामि इति मन्त्रस्य स्वरूपम् आयाति। तेन एतस्य मन्त्रस्य ऊहीकृतस्य सत्वात् अत्र अनेन मन्त्रेण सूर्याय जुष्टं प्रदीयते, तर्हि तस्यापि यागस्य सफलता भवति। एवं रूपेण एतस्य प्रतिपादनं वर्तते। अत्र अन्योपि विचारः कश्चन वर्तते। कः विचारः वर्तते? तत्र विचारः अयं वर्तते, यत् अग्नये त्वा जुष्टं निर्वपामि इति मन्त्रः वेदे पठितः, तर्हि अत्र तु वेदत्वं वर्तते, किन्तु सूर्याय त्वा जुष्टा निर्वपामि इति मन्त्रत्वं कथं स्यात्? मन्त्रत्वाभावे तत्र अदृष्टानुपपत्तिः। यतो हि मन्त्रेण यदा तत्कार्यं याग विषये विधीयेत तदैव अदृष्टस्य पुण्यादेः समुत्पत्तिर्जायते। यद वाक्यम् अमन्त्रं वर्तते तेन प्रयोगेण अदृष्टस्य उत्पत्तिर्न सम्भवेत्। तर्हि यागे एतस्य प्रयोगः कथं स्यात्? अदृष्टोत्पत्तेरभावात् इति कश्चन अत्र प्रश्नः उदेति। तत्र उच्यते, अयं प्रश्नः तत्र नागेशभट्टेनापि उत्थापितः उद्योतटीकायां। सः कथयति, यद्यपि ऊहे न मन्त्रत्वं तथापि एकदेशस्योहेपि अनेक पद समुदाय मंत्रत्व प्रतिज्ञानात् तद्घटिते समुदाय मंत्रत्व व्यवहारः कर्मणः सांगत्वं च बोध्यम्। अत्र कथयति यत् मुख्यतया यागक्रिया संपादनीया इति आदेशः वर्तते वेदस्य शौर्यं चरुं निर्वपेत् ब्रह्मवर्चस्कामः इति वचनेन। तर्हि तस्य यागस्य विधानं कथं संभवेत् ऊहं विना? ऊहः कथं भवेत्? यतो हि तादृशं स्वरूपं मन्त्रस्य प्रकृतरूपेण कुत्रापि नास्ति, यथा अग्नये त्वा जुष्टं निर्वपामि वर्तते। अतः सम्पूर्णे मन्त्रे केवलम् एकस्मिन्नेव पदे एव तत्र स्वरूप परिवर्तनं विधीयते।
फलतः तत्र यः समुदायः मन्त्रस्य वर्तते तत्र एक देशस्य एक भागस्य ऊहाकरणेन तत्र भिन्न स्वरूपस्य सत्त्वेपि यः वाक्यसमुदायः मन्त्रस्य वर्तते तस्मिन् न कश्चन अन्यः विकारः कृतः वर्तते। अतः यः समुदायः भवति तत्रापि मन्त्रत्व व्यवहारः भवति यागांगस्य तस्य सत्त्वात्। तो अतः तत्रापि मंत्रत्वं स्वीक्रियते, अन्यथा तत्कर्म विधानं स्यात्। तो कर्म विधानान्यथानुपपत्त्या वेदस्यैव कथनेन तथा करणात् तत्र मंत्रत्वं सिद्ध्यति। यथा परंपरायां तत्र विचार विषये यागकर्मणि तत्र स्थपतिं याजयेत् इत्येव वाक्यं वर्तते। यद्यपि शूद्राणां यागे प्रवेशः न भवति कश्चन परंपरायां नियमः, तेषां वेदाध्ययनमपि वर्जितं वर्तते, तथापि स्थपतिं याजयेत् इति वाक्येन स्वतः तत्र याजनक्रियायां तत्र प्रयोगः प्रवेशस्य दृश्यते। तथैव तत्रापि तस्य यागार्हत्वं तत्र गम्यते तस्मिन् विषये। एवमेव तत्र प्रमाणं किमस्ति तस्मिन् विषये वेदः प्रमाणं वर्तते। स्थपतिं याजयेत् इत्यादि वाक्यं रूपम्। एवमेव अत्रापि शौर्यञ्चरु निर्वपेत् ब्रह्मवर्चस्कामः इति वेदवाक्यमेव तत्र प्रमाणं भवति। यत् ऊहाकरणेनापि विहितं यत् मन्त्रस्वरूपं तत्रापि वेदत्वं मन्त्रत्वं च विद्यते एव। तस्मादपि अदृष्टोत्पत्तिर्भवति इति निश्चीयते। एवं रूपेण अत्र समाधानं जायते। अत्र अद्यतनः सर्वोऽपि विषयः यः विचारितः आसीत् मन्ये व्याख्यातः वर्तते। यद्यपि अद्य अष्टमी तिथि, अष्टम्यां तिथौ प्रत्पत्तिथौ च अस्माभिः न विधीयते, किन्तु दिनत्रयं पाठं चलेत् इति कश्चन नियमः परम्परायां विदितः कृत्वा अद्यापि अध्यापनं जातं। श्वः परश्वः भविष्यत्येव यथाक्रमम्। अधुना अत्रै विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्। साधु।